अस्य श्री सुब्रह्मण्य सहस्रनाम स्तोत्रमाला महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री सुब्रह्मण्यो देवता शरज्जन्माक्षय इति बीजम् शक्तिधरोऽक्षय कार्तिकेय इति शक्तिः क्रौञ्चधर इति कीलकम् श्रीशिखिवाहन इति कवचम् श्रीषण्मुखाय इति ध्यानम् श्रीसुब्रह्मण्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ शं ओंकारस्वरूपाय ओजोधराय ओजस्विने।